हरिद्रा सौभाग्यद्रव्याणि समर्पयामि पुष्पैः पूजयामि केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः कर्माय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभायनो वैवाह वन्द्यापुत्रप्रदो दिग्गस्सुन्दरमुद्रितो ग्रामः पापापहस्तं दये पूजयामि केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः कर्माय नमः ओं वामनाय नमः ओं श्रीधरतावाप्तिरः सज्जनानां निखिलगुणगणार्णो नित्यनिर्मुक्तदोषः नो वैवाह वन्द्यापुत्रप्रदो दिग्गस्सुन्दरमुद्रितो ग्रामः पापापहस्तं दये सुमुक्षिगदादोजाः सर्वेण सिद्धिदक्षिणा స్తోత్రం ఎప్పుడే భక్తిపూర్వకం తస్య కుష్ఠాదిరోగాణాం